लक्ष्मीनिवासनिलयं विलीनविलयन् निधायहृदिवीरम् आत्मानुशासनमहं वक्ष्ये मोक्षाय भव्यानां दुःखाद्बिभेषि नितरामभिवाञ्छति सुखमतोऽहमप्यात्मन् दुःखापहारी सुखकर मनुष्यास्मि तवानुमतमेव यद्यपि कदाचिदस्मिन् विपाकमधुरं तथापि कटुकिञ्चित् त्वन्तस्मान्मा भयशीर्यथातुरो भैषजादुग्रात् जनाघनाश्च वाचाला सुलभास्युर्वृथोत्थिता दुर्लभा ह्यन्तरार्धास्ते जगदभ्युजिहीर्षिवः प्राज्यः प्राप्तसमस्तशास्त्रहृदयः प्रव्यक्तलोकस्थिति प्रास्ताशा प्रतिभा परः प्रशमवान् प्रागेव दृष्टोत्तर प्राया प्रश्नसः प्रभु परमनो हारी परा निन्दया ब्रूयाद्धर्मकथाङ्गणी गुणनिधिः प्रस्पष्टमिष्टाक्षरः श्रुतमविकलं शुद्धावृत्तिः परप्रतिबोधने पर्णतरुद्योगो मार्गप्रवर्तन सद्विधौ बुधनुतिरनुत्सेको लोकज्यता मृदुता स्पृहा यतिपतिगुणा यस्मिन्नन्ये च सोऽस्तु गुरुः सतां भव्यं किं कुशलं ममेति विमृशन् दुःखाद्भृशं भीतवान् सौख्येशी श्रवणादिबुद्धिविभवा श्रुत्वा विचार्य स्फुटं धर्मं शर्मकरं दयागुणमयं युक्तागमाभ्यां स्थितं गृह्णन् धर्मकथां श्रुतावधिकृतः शास्यो निरस्ताग्रह पापात् दुःखं धर्मात् सुखमिति सर्वजन सुप्रसिद्धमिदं तस्माद् विहाय पापं चरतु सुखार्ती सदा धर्मं सर्वः प्रेप्सति सत्सुखाप्तिमचिरात् सा सर्वकर्मक्षयात् सद्वृत्तात् सच तच्च बोधनीयतं सोऽप्यागमात् सश्रुतेः सा चाप्तात् स च सर्वदोषरहितो रागादयस्तेप्यतः तन्युक्त्या सुविचार्य सर्वसुखदं सन्तः श्रयन्तो श्रिये श्रद्धानन्दविधं त्रिधा दशविधं मोढ्याद्यपूर्णं सदा संवेगादिविवर्धितं भवहरं त्यज्ञानशुद्धिप्रदं निश्चिन्वन्नवसप्ततत्त्वमचलप्रासादमारोहतां सोपानं प्रथमं विनेय विदुषा माध्येयमाराधना आज्ञामार्गसमुद्भवमुपदेशात् सूत्रबीजसङ्क्षेपात् विस्तारार्थाभ्यां भवमवपरमावादिगाढञ्च आज्ञा सम्यक्त्वमुक्तं यदुत विरुचितं वीतरागाज्यैव त्यक्तग्रन्थप्रपञ्चं शिवममृतपथं श्रद्धधन्मोहशान्ते मार्गश्रद्धानमाहुः पुरुषवरपुराणोपदेशोपजाता या संज्ञानागमाब्धे प्रसतिभिरुपदेशादिरादेशि दृष्टिः आकर्ण्याचारसूत्रं मुनिचरणविदे सूचनं श्रद्धधानः सुक्तासौ सूत्रदृष्टि दुरधिगमगतेरर्थसार्थस्य बीजैः निश्चिज्जातोपलब्धे रसमशमवशात् बीजदृष्टिपदार्थान् संक्षेपेण बुद्ध्वा रुचिमुपगतवान् साधु संक्षेपदृष्टिः यः श्रुत्वा द्वादशाङ्गी कृतरुचिरत्तं विद्धि विस्तारदृष्टिं संजातार्थात् कुतश्चित् प्रवचनवचनान्यन्तरेणार्थदृष्टि दृष्टिसाङ्गाङ्गबाह्य प्रवचनमवगाह्योत्थिता यावगाढा कैवल्यालोकितार्थे रुचिरिः परमावादिगाढेतिरूढा समबोधवृत्ततपसां पाषाणस्येव गौरवं पुंसः पूज्यं महामणेरेव तदेव सम्यक्त्वसंयुक्तम् मिथ्यात्वातङ्कवतो हिताहितप्राप्तिनाप्तिमुग्धस्य कालस्यैव तवेयं सुकुमारेव क्रिया क्रियते विषयविषमासनोत्थित मोहज्जर्जनिततीव्रतृष्णस्य निशक्तिकस्य भवतः प्रायः पेयाद्युपक्रमः श्रेयान् सुखितस्य दुःखितस्य च संसारे धर्म एव तव कार्या सुखितस्य तद्विवृद्ध्यै दुःखभुजस्तदुपघाताय धर्मारामतरूणां फलानि सर्वेन्द्रियार्थसौख्यानि संरक्षितास्तस्तान्युच्चनु यैस्तैरुपायस्त्वं धर्मः सुखस्य हेतुर्न विराधका स्वकार्यस्य तस्मात् सुखभङ्गबिया मा भूधर्मस्व विमुखस्त्वं
धर्मादवाप्त विभवो धर्मं प्रतिपाल्य भोगमनुभवतु बीजादवाप्त धान्य कृषिवलस्तस्य बीजमिव संकल्प्यं कल्पवृक्षस्य चिन्त्यं चिन्तामणेरपि असंकल्प्यमसिञ्चिन्त्यं फलं धर्मादवाप्यते परिणाममेव कारणमाहुः खलु पुण्यपापयो प्राज्ञा तस्मात् पापापचया पुण्योपचयश्च सुविधेयः तत्त्वा धर्मविघातं विषयसुखान्यनुभवन्ति ये मोहात् आच्छिद्य तरुन्मूलात् फलानि गृह्णन्ति ते पापाः कर्तृत्वहेतुकर्तृत्वानुमते स्मरणचरणवचनेषु सर्वताभिगम्यः स कथं धर्मो न संग्राह्य धर्मो वशेन मनसि यावदलंस तावद्धन्ता न हन्तुरपि पश्य गतेत तस्मिन् दृष्टा परस्परहतिर्जनकात्मजानान् रक्षा ततोऽस्य जगता खलु धर्म एव सुखानुभावात् पापं तद्हेतुघातकारकारम्भात् नाजीर्णं मिष्टान्ननु तन्मात्रादिक्रमणात् अप्येतन मृग्यादिकं यदि तव प्रत्यक्ष दुःखास्पदं पापैराचरितं पुरातिभेदं सौख्याय संकल्पता संकल्पं तमनुज्झितेन्द्रियसुखैरासेविते धीदने धर्मे कर्मणि किं करोति न भवान् लोकद्वयश्रेयसि भीतमूर्तिगतत्राणा निर्दोषा देहवित्तका दंतलग्नतृणाघ्नन्ति मृगीरण्येषु का कथा यत्शून्यदेन दम्भस्ते आनृतपातकादिपरिहारात् लोकद्वयहितमर्जय धर्मार्थ यशः सुखायार्थं पुण्यं कुरुष्व कृतपुण्यमनीदृशोऽपि नोपद्रवो विभवति प्रभवेच्च भूत्यै सन्तापयन् जगदशेषमशीतरश्मिः पद्मेषु पश्य विदधाति विकासलक्ष्मीं नेता यस्य बृहस्पतिः प्रहरणं वज्रं सुरासैनिका स्वर्गो दुर्गमनुग्रह खलु हरैरे रावणतो वारण त्याश्चर्यबलान्वितोऽपि बलिभग्नः परैः संगरैः तद्व्यक्तन्ननु दैवमेव शरणं दिग्दिग्वृथा पौरुषं भर्तारः कुलपर्वता इव भुवो मोहं विहाय स्वयं रत्नानां निधिया पयोधय इव व्यावृत्य वित्तस्पृहा स्पृष्टाकैरपि नो नभो विभूतया विश्वस्य विश्रान्तये सन्त्यद्यापि चिरन्तनान्तिकचरा सन्तः कियन्तोऽप्यमी पिता पुत्रं पुत्र पितरमभिसन्धाय बहुधा विमोहादिहेते सुखलभमवाप्तुं नृपपदं हो मुग्धो लोको मृतिजनं दष्टान्तर्गतो न पश्यत्यंश्रान्तं तनुमपहरन्तं यमममम् अन्धादयं महानन्दो विषयान्धीकृतेक्षणः चक्षुषन्धो न जानाति विषयान्धो न केनचित् आशागर्तः प्रतिप्राणी यस्मिन् विश्वमणुपमं कस्य कियं कियदायाति वृथा वो विषयेषिता आयुः श्रीवपुरादिकं यदि भवेत् पुण्यं पुरोपार्जितं स्यात् सर्वन्न भवेन्न तच्च नितरा मायासितेऽप्यात्मनि इत्यार्यासु विचारकारकुशला कार्यत्र मन्दोद्यमा द्रागागामि भवार्थमेव सततं प्रीत्या यतन्तेतरां कः स्वादो विश्वेश्वसु कटुविषप्रख्येष्वलं दुःखिना यान्नन्वेष्टुमिव त्वया शुचीकृतं येनाभिमानामृतम् आज्ञातं कर्णैर्मना प्रणदिभिः पित्तज्वराभिष्टवत् कष्टन्रागरसै सुधिस्त्वमपि सन् व्यत्यासितास्वादनः अनिवृत्तिर्जगत्सर्वं मुखादवशि यत् तस्याशक्तितो भोक्तुं वितनोर्भानुसोमवत् साम्राज्यं कथमप्यवाप्य सुचिरात् संसारसारं पुनः तत्यक्त्वेव यतिक्षितिस्वर्वरा प्राप्ता श्रियं शाश्वतीं त्वं प्रागेव परिग्रहान् परिहर त्याज्यान् गृहीत्वापि ते मा भूत्मौदिकमोदकव्यतिकरन् सम्पाद्य हास्यास्पदं सर्वं धर्ममयं क्वचिदपि प्रायेण पापात्मकं पापे यत्तद्वैवत् करोति चरितं प्रज्ञाधनानामपि तस्मादेश तदन्धरज्जुवलनं स्नानं गजस्याथवा मत्तोन्मत्तविचेष्टितं नहि हितो गेहाश्रमः सर्वथा कृष्टोक्त्वाब्नपति निषेव्य बहुशो भ्रान्त्वा वनेम्भो निधौ किं क्लिशनासि सुखार्थमत्र सुचिरं हा कष्टमज्ञानता तेलन्तं सिकता स्वयं मृग्यसे वाञ्छेद्विषाज्जीवितुं
नन्वाशाग्रह निग्रहा तब सुखं नाज्ञात में तत्वया। आशा हुताशनग्रस्त वस्तुच्चैर्वंश जांजना अकिलेत सुखच्छायां दुख घरमापनो दिनः। खातेभ्यास जलाशया जनिशिला प्रारब्ध निर्वाहिणा यो भेदी रसातला बदितता कृच्छात्सुतोच्छं किल। क्षारम्बार्युद्गात् तदपि उपहतं पूतिक्रमिश्रेणिभिः शुष्कं तच्च पिपासितोऽस्य सहसा कष्टं विधिश्चेष्टितम्। शुद्धिर्धनेर्विवर्धन्ते सतामपि न सम्पदा न हि स्वच्छाम्बुवि पूर्णा कदाचिदपि सिन्धवा। अधर्मो यत्र नाधर्मस्तत्सुखं यत्र नासुखं तज्ज्ञानं यत्र नाज्ञानं सा गतिर्यत्र नागतिः। अर्थादिभिर्विषयलोलविचारशून्य क्लिशनासि यन्मुहुरिहार्थपरिग्रहार्थं तच्चेष्टितं यदि सकृत्परलोकबुद्ध्या न प्राप्यते ननु पुनर्जननादिदुःखं। सङ्कल्पेदमनिष्टमिष्टमिदमित्यज्ञातयाथात्मको बाह्ये वस्तुनि किं वृथैव गमयस्यासज्जकालं मुहुः। अन्तः शान्तिमुपेहि यावद्दय प्राप्तान्तकप्रस्फुर ज्वालाभीषणजाठरानलमुखे भस्मीभवेन्नो भवान्। आयातोऽस्यति दूरमङ्गपर्वा नासासरित्प्रेरिता किन्नावेशि ननु त्वमेव नितरा मेनान्तरितुं क्षमः। स्वातन्त्र्यं वृजयासि तीरमचिरान्नो चेद् दुरन्तान्तकः ग्राह्यव्यात् गभीरवक्त्रविषमे मध्ये भवाब्धिर्भवेः। स्वाद्यादयदुज्झितं विषयैर्व्यावृत्तकौतूहलैस्तद्भूयोऽप्यविकुत्सयन्नभिलषस्य प्राप्य पूर्वं यथा जन्तु किं तव शान्तिरस्ति न भवान् यावद्दुराशामिमा। मंह संहति वीर बैरी प्रतना श्रीवैजयन्तीं हरेत्। भङ्क्त्वा भावि भवांश्च भोगि विषमान् भोगान् भुभुक्षुर्भृशं मृत्वापि स्वयमस्तभीतिकरुणा सर्वान् जिघांसुर्मुदा। यद्यत्साधु विगर्हितं हतमतिस्तस्यैव धिक्कामुका कामक्रोधमहाग्रहा हितमना किंकिन्न कुर्याज्जनः। सो यस्य जनीयः स एव दिवशो ह्यस्तस्य सम्पद्यते स्थैर्यन्नाम न कस्यचित् जगदिदं कालानिलोन्मूलितं। भ्रातर्भ्रान्तिमपास्य पश्यसितरां प्रत्यक्षमक्ष्णोर्न किं येनात्रेव मुहुर्मुहुर्बहुतरं बद्धस्पृहो भ्राम्यसि। संसारे नरकादिषु स्मृतिपथेऽप्युद्वेगकारिण्यलं दुःखानि प्रतिसेवितानि भवता तान्येवमेवासतां। तत्तावत् स्मरसस्मरस्मितसितापाङ्गैरनङ्गायुधैर्वामानां हिं दग्धमुग्धतरुवद् यत्प्राप्तवान् निर्धनः। उत्पन्नोऽस्यसि दोषधातुमलवद्देहोऽसि कोपादिवान् सा दिव्यादिरसि प्रहीणचरितो सस्यात्मनो वञ्चका। मृत्युव्यात्तमुखान्तरोऽसि जरसा ग्रस्तोऽसि जन्मिन् वृथा किं मत्तोऽस्यसि किं हितारिरहिते किं वासि बद्धस्पृहः। उग्रग्रीष्मकठोरघर्मकिरणस्फुरजगद्गवस्तिप्रभैः सन्तप्तः सकलेन्द्रियैर्महो संवृद्धतृष्णो जना। अप्राप्याभिमतं विवेकविमुखा पापप्रयासाकुलस्थो योपान्तदुरन्तकर्दमगतः क्षीणोक्षवत् क्लिश्यते। लब्धेन्धनो ज्वलत्यग्निः प्रशाम्यति निरिन्धनः ज्वलत्यभयथाप्युच्चैरहो मोहाग्निरुत्कटः। किं मर्माण्यभिनन्यभीकरतरो दुःकर्मगर्मुद्गणा किं दुःखज्वलनावली विलसितैर्नालेडिदेहश्चिरं। किं गर्जद्यमतुर्भैरवरवान्नाकर्णयन् येनायं न जहाति मोहविहितां निद्रामभद्राञ्जनः। तादात्म्यं तनुभिः सदानुभवनं पाकस्य दुष्कर्मणो व्यापारः समयं प्रति प्रकृतिभिर्गाणं स्वयं वन्दनं। निद्रा विश्रमणं मृते प्रतिभयं सस्वन्मृतेश्च ध्रुवं। जन्मिन् जन्मनि ते तथापि रमसे तत्रैव चित्रं महत्। स्थिस्तूलतुलाकलापघटितं नद्धं निरस्नायुभेश्चर्माच्छादितमस्रसान्दपिशितैर्लिप्तं सुगुप्तं खलैः कर्मारातिभिरायुरुद्गनिगला लग्नं शरीरालयं। कारागारमवेहिते हतमते प्रीतिं वृथा मा कृथा।
शरणं वो बन्धमूलं चिरपरिचितदारा द्वारमापद्ग्रहाणां परिमशतपुत्रा शत्रवा सर्वमेतत् त्यजत भजत धर्मं निर्मलं शर्म कामा तत्कृत्यं किमिहेन्दनेरिव धनैराशाग्निसन्दक्षणैः सम्बन्धेन किमङ्ग शश्वदशुभैः सम्बन्धिभिर्बन्धुभिः किं मोहाहि महाबिलेन सदृशा देहेन गेहेन वा देहिनि याहि सुखाय ते समममुं मागाः प्रमादं मुधा आदावेव महाबलैरविचलं पट्टेन बद्धा स्वयं रक्षाध्यक्ष भुजासि पंजरवृता अमंत संरक्षिता लक्ष्मीर्दीपशिखोपमा क्षितिमतां हा पश्यतान् नश्यति प्रायः पातित चामरा निलहते वान्यत्र काशानृणां तो भयाग्रबातारी दारुदरगकीटवत् जन्म मृत्यु समाश्लिष्टे शरीरे बत सीदसि नेत्रादीश्वर चोदिता सकलुषो रूपादिवेश्वाय किम् प्रेष्यासि दसिकोत्सितव्यतिकरैरंहास्यलं भृङ्गयन् नीत्वा तानि भुजिष्यतामकलुषो विश्वं विसृज्यात्मवान् नात्मानं घिनुसत्सुखी धुतरजा सद्वृत्तिभिर्निवृत अर्थिनो धनमप्राप्य धनिनोऽप्यवृतप्तितः कष्टं सर्वेऽपि सीदन्ति परमेखा सुखी सुखी परायत्तात् सुखात् दुःखं स्वायत्तं केवलं वरम् अन्यथा सुखी नामानः कथमान् संस्तपश्विना देतत् स्वच्छन्दं विहरणमकार्पण्यमसिनं सहायै संवासं श्रुतमुपसमेकश्रमफलं मनोमन्दस्पन्दं बहिरपि चिरायाति विमृशन् न जाने कस्येयं परिणतिरुदारस्य तपसः विरतिरुतला शास्त्रे चिन्ता तथा करुणापरा मतिरपि सदेकध्वन्तः प्रपंच विभेदनी अनुशंतपश्चर्या चान्ते यथोक्त विधान तो भवती महतां नाल्पस्येदं फलं तपसो विधे उपाय कोटि दूरक्षे श्वतस्तता यतोन्यता सर्वतः पतन प्राये काये कोयं तवाग्रह अवश्यं नश्वरे रेभिरायुकायादिभिर्यदि शाश्वतं पदमायाति मुधायातमवेहिते गन्तुमुच्छ्वास निःश्वासैरभ्यस्तेष सन्ततं लोका पृथगितो वाञ्छत्यात्मानमजरामरं गलत्यायुः प्राय प्रकटितघटीयन्त्रसलिलं खलाकायोप्यायुर्गतिमनुपतत्येष सततं किमस्यान्यैरन्यैर्द्वयमयमिदं जीवितमिह स्थितो भ्रान्त्या नावि स्वयमेव मनुते स्थास्नुमपधिः श्वासाखेदजन्यत्वात् दुःखमेवात्र जीवितं तद्विरामो भवेन् मृत्युर्नृणां भणकुतः सुखं जन्मतालद्रुमाज्जन्तु फलानि पृच्छत्यानधा प्राप्य मृत्युभूभागमन्तरे स्युः कियच्चिरम् क्षितिजलदिभिः सङ्ख्यातीतैर्बहिः पवनैस्त्रिभिः परिवृतमता खेनादस्तात् खलासुरनारकान् उपरि दिवजान् मध्ये कृत्वा नरान् विधिमन्त्रिणा पतिरपि नृणां त्रातानेको ह्यलङ्घ्यतमोऽन्तकः विज्ञातस्थानो व्यपगततनुपापमलिनः खलो राहुर्भास्वद् दशशतकराक्रान्तभुवनं स्फुरन्तं भास्वन्तं किल गिलतिहा कष्टमपर परिप्राप्ते काले विलसति विधौ को हि बलवान् पादमोहमदविह्वलमेव विश्वं वेधा स्वयं गतघृणष्टकबध्यथिष्टं संसारभीकरमहागहनान्तराले हन्ता निवारयितुमत्र हि कः समर्थः कदा कथं कुतः कस्मिन् नित्यतर्कः खलोऽन्तकः प्राप्नोत्येव किमित्याद्यं यतध्वं श्रेयसे बुध सामवायिकं मृत्योरेकमालोक्य कञ्चन देशं कालं विधिं हेतु निश्चिन्ता सन्तु जन्तवः अपहितमहाघोरद्वारं न किन्नरकापदा मुपकृतवतो भूया किन्ते न चेदमपाकरोत् कुशलविलयज्ज्वालाजाले कलत्र कलेवरे कथमे भवानत्र प्रीता पृथक् जन दुर्लभे।
व्यापद पर्वमयं विराम विरसं मूलेप्य भोगोचितं विश्वक्षुच्छतपातकुष्ठकुथिता दुग्राम यैश्छिद्रितं मानुष्यं गुणभक्षितेक्षु सदृशं नामेकरम्यं पुनः निस्सारं परलोकबीजमचिरात् कृत्वेह सारीकुरु सुप्तो मरणाशंका प्रबुद्धो जीवितोत्सवं प्रत्यहं जनयत्येष तिष्ठित्काये कियच्चिरं सत्यं वदात्रि यदि जन्मनि बन्धकृत्य माप्तं त्वया किमपि बन्धुजनाद्धितार्थम् एतावदेव परमस्ति मृतस्य पश्चात् सम्भूय कायमहितं तव भस्मयन्ति जन्म संतान सम्पादि विवाहादि विधायिन स्वापरेस्य सकृत् प्राणहारिणो न परे परे रेधनेन्दन संभारे प्रक्षिप्यासाहुतासने ज्वलन्तं मन्यते भ्रान्ता शान्तं संदुक्षणे क्षणे पलितच्छलेन देहान् निर्गच्छति शुद्धिरेव तव बुद्धे कथमिव परलोकार्थं जरीवराकस्तदा स्मरति इष्टार्थोद्यदवाप्त तद्भव सुखे चारंभसी प्रस्फुरन् नानामानस दुख बाडवशिखा संदीप्तिताभ्यंतरे मृत्युत्पत्ति जरा तरंग चपले संसार घोरार्णवे मोहग्राह विदारितास्य विवरा दूरे चरा दुर्लभा व्युच्छन्नैः सुख परिकरैर्लालिता लोलरम्यै श्यामांगीनां नयन कमलेरर्चिता यौवनान्तं धन्योऽसि त्वं यदि तनुरियं लब्धबोधिर्मृगीभिर्धारण्ये स्थलकमलिनी शङ्कया लोक्यते ते बाल्ये वेत्सि न किञ्चिदप्य परिपूर्णाङ्गो हितं बाहितं कामन्धा खलु कामिनी द्रुमघ्ने भ्राम्यन् वने यौवने मध्ये वृद्धतशार्जितुं वशुपशु क्लिश्नासि कृष्यादिभिर्वार्धक्येर्धमृतः क्व जन्म फलिते धर्मो भवेन्निर्मलः बाल्येऽस्मिन् यदनेन ते विरचितं स्मर्तुं च तन्नोचितं मध्ये चापि धनार्जनव्यतिकरैः तन्नास्ति यन्नार्पितं वार्धक्येऽपविभूय दन्तदलनाद्यच्चेष्टितन्निष्ठुरं पश्चाद्याभिविधिर्वशेन चलितुं वाञ्छस्य हो दुर्मते अश्रोत्रीव तिरस्कृता परतिरस्कारश्रुतीनां श्रुति चक्षुर्वीक्षितुमक्षमं तव दशा दूष्याभिमान्यं गतं भित्तेवाभिमुखान्त कादतितरां कायोप्ययं कम्पते निष्कम्पस्त्वमहो प्रदीप्तभवने प्यासे जरा जर्जरे अतिपरिचते स्ववज्ञा नवे भवेत् प्रीतिरीतिः जनवादः त्वं किमिति मृषा कुरुषे दोषाशक्तो गुणेश्वरता शेर्न भुक्तमतिकर्कशमम्भसापि नो सङ्गतं दिनविकासि सरोजमित्थं नालोकितं मधुकरेण मृतं व्रथैव प्रायः कुतो व्यसनिनां स्वहिते विवेकः प्रज्येव दुर्लभा सुष्ठुर्दुर्लभासान्यजन्मने तां प्राप्ये प्रमाद्यन्ति ते शोच्याः खलु धीमतां लोकाधिपाचितिभुजो भुवि येन जाता तस्मिन् विदोषति हि सर्वजनप्रसिद्धे शोच्यन्तदेव यदि स्पृहणीय वीर्यास्तेषां बुधाश्च बत किङ्करतां प्रयान्ति यस्मिन् अस्ति स भूभृतो धृतमहावंशः प्रदेशः परः प्रज्ञापारमिता धतोन्नतिधना मूर्ना ध्रियन्ते श्रिये भूयांस्तस्य भुजङ्गदुर्गमतमो मार्गो निराशस्ततो व्यक्तं वक्तुमयुक्तमार्यमहतां सर्वार्थसाक्षात्कृतः शरीरेऽस्मिन् सर्वा शुचिनि बहुदुःखेऽपि निवसन् व्यरंसीनो नैव प्रथयति जनः प्रीतिमधिकाम् इदं दृष्ट्वाप्यस्माद् विरमेतुमेनं च यतते यतिर्याताख्याने परहितरतिं पश्य महता इत्थं तथेपि बहुना किमुदीरितेन भूयस्व एव ननु जन्मनि भुक्तमुक्तम् एतावदेव कथितं तव संकलय्य सर्वापदां पदमिदं जननं जनानाम् अन्तर्वान्तं वदन विविरे श्रुत्रशार्ता प्रतीच्छन् कर्मा यत्ता सुचिरमुदरा वस्करे वृद्धगृध्या निष्पन्दात्मा क्रमिसहचरो जन्मनि क्लेशभीतो मन्ये जन्मिन्नपि च मरणात् तन्निमित्तं बिभेषि अजाकृपाणीयमनुष्ठितं त्वया विकल्पमुग्धेन भवादितः पुरा यदत्र किञ्चित् सुखरूपमाप्यते तदार्यविध्यन्तकवर्तकीयम् आकष्टमिष्टवनिताभिरकाण्ड एव चण्डो विखण्डयति पण्डितमानिनोऽपि
पश्चाद्भुतं तदपि धीरतया सहन्ते दग्धुं तपोग्निभिरमुन्न समुत्सहन्ते अर्थेभ्यस्तृणवद्विचिन्त्य विषयान् कश्चिच्छ्रियन् दत्तवान् पापान्तामवतर्पिणी विगणयन्नादात्परस्त्यक्तवान् प्रागेवाकुशलां ब्रह्मस्य सुभगोऽप्यन्यहो न पर्यग्रही देते ते विदितोत्तरोत्तरवरा सर्वोत्तमास्त्यागिनः विरज्य सम्पदा सन्तस्त्यजन्ति किमिहाद्भुतम् मा बमीत् किं जुगुप्सावान् सुभुक्तमपि भोजनं श्रियन्तजन् जडः शोकन् विस्मयन् सात्विकः सतां करोति तत्त्वविचित्रं न शोकं न च विस्मयं ब्रह्मश्चुच्चिर्गर्भात् प्रभृतिमिति पर्यन्तमखिलं मुधापि तत्क्लेशा शुचिभयनिकाराद्य बहुलं बुधेस्त्याज्यं त्याग्याद् यदि भवति मुक्तिश्च जडधि सकस्त्यक्तुन्नालङ्खलजनसमायोगसदृशं कुबोधरागादिविचेष्टितैः फलं त्वयापि भूयो जननादिलक्षणं प्रीतिः भव्यप्रतिलोमवृत्तिभिर्ध्रुवं फलं प्राप्यसि तद्विलक्षणं दयादमस्त्यागसमाधिसन्तते पथे प्रयाहि प्रगुणं प्रयत्नवान् नयत्यवश्यं वचसामगोचरं विकल्पदूरं परमं किमप्यसौ विज्ञाननिहितमोहं कुटिप्रवेशो विशुद्धकायमिव त्यागापरिग्रहाणामवश्यमजरामरं कुरुते अभुक्तापि परित्यागात् सोच्छिष्टं विश्वमाशितं येन चित्रं नमस्तस्मै कुमारब्रह्मचारिणे अकिञ्चनोः मिथ्यासौ त्रैलोक्याधिपतिर्भवे योगी गम्यं तवं प्रोक्तं रहस्यं परमात्मना दुर्लभमशुद्धमपसुखमविदित मृतिसमयमल्पपरमायु मानुष्यमिहेव तपो मुक्तिस्तपसैव तत्तपः कार्यम् आराध्यो भगवान् जगत्त्रय गुरुर्वृत्तिसतां सम्मता क्लेशस्तच्चरणस्मृति क्षतिरपि प्रपक्षयः कर्मणां साध्यं सिद्धिसुखं कियान् परिमितः कालो मनः साधनं सम्यक् चेतसि चिन्तयन्तु विधुरं किं वा समाधौ बुधा द्रविणपप्ना प्रात्मात्माना सुखं किमिहेक्षते किमपि किमियं कामव्याधा खलीकुरुते खल चरणमपि किं स्प्रष्टुं सक्ता पराभवपांसवः वदत्तप्सोऽप्यन्यत्र मान्यं समीहितसाधनम् इहेव सहजान् रिपुन् विजयते प्रकोपादिकान् गुणाः परिणमन्ति यान् सुभिरप्ययं वाञ्छति पुरश्च पुरुषार्थसिद्धिरचरात् स्वयं यायिनी नरो न रमते कथं तप्सि तापसंहारिणी तपोवल्यां देह समुपचितपुण्यार्जितफला शलाड्वग्रे यस्य प्रसवेव कालेन गलिता व्यशुष्यच्चायुष्यं शलिलमिव संरक्षितपया सधन्या सन्न्यासा हुतभुजि समाधानचरमम् अमी प्ररूढवैराग्यास्तनुमप्यनुपालयत् तपस्यन्ति चिरन्तद्धि ज्ञातं ज्ञानस्य वैभवं क्षणार्धमपि देहेन साहचर्यं सहेतका यदि प्रकोष्ठमादाय न स्याद्बोधो निरोधकः मस्तं साम्राज्यं तृणमिव परित्यज्य भगवान् तपस्यन्निर्माण क्षुदितैव दीनः परग्रहान् लाटद्भिक्षार्थी स्वयमलभमानोऽपि सुचिरं न शोडभ्यं किं वा परमिः परैकार्यवसतः पुरागर्वादिन्द्रो मुकुलितकरा किङ्करेव स्वयं स्रष्टा सृष्टे पतिरथनिधीनान् निजसुता क्षुदित्वा षण्मासान् सकिलपुरप्याट जगति महोकेनाप्यस्मिन् विलसितमलङ्घ्यन् हतविधे प्राक् प्रकाशप्रधानः स्यात् प्रदीप इव संयमी पश्चात्तापप्रकाशाभ्यां भास्वानिभिः भासतां भूत्वा दीपतमो धीमान् ज्ञानचारित्रभास्वर स्वयमन्यं भासयत्यस्य प्रोद्भमत्कर्म कज्जलम् अशुभाच्छुभमायाता शुद्धा स्यादयमागमात् रवेरप्राप्तसन्धस्य तमसो नासमुद्गमः विधूततमसो रागस्तपः श्रुतनिबन्धना सन्ध्यारागवार्कस्य जन्तोरभ्युदयाय स व्याहाय व्याप्तमालोकं पुरस्कृत्य पुनस्तमः
रविबदरागमागच्छन् पातालतलमृच्छति ज्ञानं यत्र पुरःसरं सहचरी लज्जातपः संबलं चारित्रं शिविका निवेशनुभव स्वर्गो गुणारक्षका पन्थाश्चाप्रगुणं समाम्बुबहुला छाया तदया भावना यानं तं मुनिमापयेदभिमतं स्थानं विना विप्लवै मिथ्या दृष्टिविषान् वदन्ति फणिनो दृष्टं तदा सुस्फुटं यासामर्थविलोकनेरपि जगद्दन्दय्यते सर्वतः आस्त्वय्येव विलोमवर्तिनि भृशं भ्राम्यन्ति बद्धक्रुधः स्त्रीरूपेण विषं हि केवलमतस्तद्गोचरमास्मगाः क्रुद्धा प्राणहरा भवन्ति भुजगाष्टं वैव काले क्वचित् तेषामौषधयश्च सन्ति बहवः सद्यो विषव्युच्छिदा हन्युस्त्रीभुजगा भुरेः च मुहा क्रुद्धा प्रसन्नास्तथा योगीन्द्रानपि तन्निरोषधविषा द्रष्टाश्च दृष्ट्वापि च एतामुत्तमनायिकामभिजना जगत्प्रेयसीं ते श्रीललनां गुणप्रणयिनीं गन्तुं तवेच्छा यदि तां त्वं संस्कुरु वर्जयान् यवनिता वार्तामपि प्रस्फुटं तस्यामेव रतिं तनस्व नितरां प्रायेण शीर्ष्यास्त्रियाः जनसलिलैर्हासोच्छैस्तरङ्गोदरैः बदनकमलैर्बाह्ये रम्या स्त्रियः सरसी सम इहि वैवः प्रस्थप्रज्ञास्तटे पिपासवो विषयविषमग्राहग्रस्ताः पुनर्न समुद्गताः पापिष्ठैर्जगति विधितमभिता प्रज्वाल्यरागानलं क्रुद्धैरिन्द्रियलुब्धकैर्भयप्रदैः सन्त्रास्तिता सर्वथा हन्ते ते शरणेषिणो जनमृगा स्त्रीछद्मना निर्मितं घातस्थानमुपाश्रयन्ति मदनव्याधाधिपस्याकुलाः अपत्रपः तपोग्निना भयजुगुप्सयोरास्पदं शरीरमिदमर्ददग्धशववन्न किं पश्यसि वृथा व्रजसि किं रतिर्ननु च भीषयस्यातुरो निसर्गतरला स्त्रियस्त्वदीयता स्फुटं बिभ्यति उत्तुङ्गसङ्गतकुचाचलदुर्गदूरमाराद्वलित्रयसरिद्विषमावतारं रोमावलीकुसृतिमार्गमनङ्गमूढा कान्ताकटिविवरमित्यनकेत्रखिन्नाः वर्चोग्रहं विषयिणां मदनायुधस्य नाडीवृणं विषमनिर्वृतिपर्वतस्य प्रच्छन्नपादुकमनङ्गमहाहिरन्द्र माहुर्बुधा जगनरन्ध्रमदः सुदन्त्या अध्यास्यापि तपोवनं बत परे नारीकटिकोटरे व्याकृष्टा विषयै पतन्ति करिणा कूटावपाते यथा प्रोचे प्रीतिकरीं जनस्य जननीं प्राग्जन्मभूमि च यो व्यक्तं तस्य दुरात्मनो दुर्दितैर्मन्ये जगद्वञ्चितम् कंठस्था कालकूटोऽपि शंभो किमपि नाकरोत् सोऽपि दन्दय्यते स्त्रीभिः स्त्रियो हि विषमं विषं तव युवति शरीरे सर्वदोषैकपात्रे रतिरमृतमयूखाद्यर्थसाधर्म्यतश्चेत् ननु शुचिशुशुभेषु प्रीतिरेष्वेव साध्वी मदनमधुमधान्धे प्रायशः को विवेकः प्रियामनुभवत् स्वयं भवति कातरं केवलं परेष्वनुभवत्सु तां विषयेषु स्फुटं लादते मनो ननु न पंसकत्वति न शब्दतश्चार्थता सुधी कथमनेन सन्नुभयथा पुमाञ्जीयते राज्यं सौजन्ययुक्तं श्रुतवधुरुतपा पूज्यमत्रापि यस्मात् त्यक्त्वा राज्यं तपस्यन्न लघुरतिलघु स्यात्तपः प्रोह्य राज्यं राज्यात् तस्मात् प्रपूज्यं तप इति मनसा लोच्य धीमानुदग्रया समग्रं प्रभव भयहरं सत्तपः पापभीरु पुराशिरसि धार्यन्ते पुष्पाणि विबुधैरपि पश्चात्पादोऽपि नास्प्राक्षित् किन्न कुर्यात् गुणक्षतिः हे चन्द्रमः किमिति लाञ्छनवान् भूस्त्वं तद्वान् भवे किमिति तन्मय एव नाभू किञ्ज्योत्स्नया मलमलं तव घोषयन्त्या स्वर्भानुवन्ननु तथा सति नासि लक्ष्यः
दोषान् कांश्चन तान् प्रवर्तकतया प्रच्छाद्य गच्छत्ययं सार्धन्तैः सहसा म्रियेद्यदि गुरुः पश्चात् करोत्येष किं तस्मान्मे न गुरुतरान् कृत्वा लघुंश्च स्फुटं ब्रूते या सततं समीक्ष्य निपुणं सोऽयं खलः सद्गुरुः विकासयन्ति भव्यस्य मनोमुकुलमंसवः रवेरिवारविन्दस्य कठोराश्च गुरुक्तया लोकद्वयं हितं वक्तुं श्रोतुं च सुलभाः पुरा दुर्लभा कर्तुमद्यत्वे वक्तुं श्रोतुं च दुर्लभा गुणगुणविवेकिभिर्विहितमप्यलन्दूषणं भवेत् सदुपदेशवन्मतिमता मतिप्रीतये कृतं किमपि धाष्टतास्तवनमप्यतीर्थोषितैः न तोषयति तन्मनांसि खलु कष्टमज्ञानता त्यक्त्वहेत्वान्तरापेक्षो गुणदोषनिबन्धनौ यस्यादान परित्यागो सा एव विदुषं वरः हित्वा हिते स्थित्वा दुर्दि दुःखाय से भृशं विपर्येतयोरेदित्वं सुखायिष्यसे सुधीः मे दोषांस्तेषां प्रभुवन ममीभ्यो नियमिता गुणाश्चेते तेषामपि भवन मे तेभ्य इति यः त्यजंस्त्याजान हेतून झटति हित हेतून प्रतिभजन सविद्वान सद्वृत्ता सही निधि सौख्य यशशो साधारणो सकल जंतु सुवृद्धिनाशौ जन्मांतरार्जित शुभाशुभ कर्म योगात् धीमांसयः सुगति साधन वृद्धिनाश तद्व्यत्ययाद् विगत धीर परोभ्यधायि कलो दंडो नीति सचनपतिभिस्ते नृपतयो नयन्त्यर्थं ते न च धन दोस्त्याश्रमवतां नतानामाचार्या नहि नतिरता साधुचरिता तपस्तेषु श्रीमन्मणैव जाता प्रविरला ते ये मुनिमानिनः कवलिता कान्ता कटाक्षिक्षणैः रङ्गालग्न शरावसन्न हरिण प्रख्या भ्रमन्त्याकुला संधर्तुं विषयाटविस्थलतले स्वान्कोप्यहो न क्षमा मा ब्राजीन् मरुदाहताभ्रचपलैः संसर्ग में विर्भवान् गेहं गुहा परिददासि दिशो विहायः व्यानमिष्टमशनं तपसो विवृद्धिः प्राप्तागमार्थ तव सन्ति गुणाः कलत्रमप्यार्थवृत्तिरसियासि वृथैव याञ्चाम् परमाणुः परन्नाल्पन्नवसो नामहत्परम् इति ब्रुवन् किमाद्राक्षीन्नेमो दीनाभिमानिनौ याचितुर्गौरवन्दातुर्मन्ये सङ्क्रान्तमन्यथा तद्वस्तो कथं स्याता मेतौ गुरुलघु तदा अधो जिगक्षवो यान्त्यूर्ध्वमजिक्षवः इति स्पष्टं वदन्तौ वा नामोन्नामोत्तलान्तयो स्वमाशासते सर्वे न स्वं तत्सर्वतर्पीयत् अर्थी वैमुख्य संपादी सस्वत्वा निस्वतावरम आशा खनीरतीवा भूदगादा निधिभिश्च या सापियेन समीभूता तत्ते मानधनंधनम आशा खनीरघादेय मदा कृज्जगत्रया उत्सर्प्योपसर्प्य तत्रस्था नहो सद्भिः समीकृता विहितविदना देहस्थितैः तापांस्योपभृङ्गयन् नश्नं परैर्भक्त्या दत्तं क्वचित् कियदीच्छति तद्विनित्रान् लज्जा हेतु केलास्य महात्मन कथमय महो गृह्णात्यन्यान् परिग्रह दुरग्रहान् दातारो ग्रहचारिणा किल धनं देयं तदत्रासनं गृह्णन्ता स्वशरीरतोऽपि विरता सर्वोपकारेच्छया लज्जेशेव मनुष्यनाम् अनुपुना कृत्वा कथं तत्फलं रागद्वेषवशी भवन्ति तदिदं चक्रेश्वरत्वं कलेः आमृष्टं सहजं तावत् जगति बोधाधिपत्यं तथा सौख्यं चात्मसमुद्भवं विनिहितं निर्मूलतः कर्मणा देन्या तद्विहितेस्त्वमिन्द्रियसुखैः सन्तृप्यसे निस्त्रप सत्वं यश्चिर्यातनाकदशनैर्बद्धस्थितस्तुष्यसि तृष्णाभोगेषु चेद्भिक्षो सस्वाल्पं स्वरेव ते प्रतीक्षपाकं किं पीत्वा पेयं भुक्तिं विनाशयेः निर्धनत्वं धनं येषां मृत्युरेव हि जीवितं किं करोति विदिस्तेषां सताञ्जानेकचक्षुषां जीविताशा धनाशा च येषां तेषां विधिर्विधि किं करोति विदिस्तेषां येषामाशा निराशता पराङ्कोटिसमारूढौ द्वावे वै स्तुतिनिन्दयो यस्त्यजेत् तपसे चक्रं यस्तपो विषयाशया त्यजतु तपसे चक्रं चक्री यतस्तपसः फलं सुखमनुपमं सूत्रं नित्यं ततो न तदद्भुतम् इदमी महच्चित्रं यत्तद्विषं विषयात्मकं पुनरपि सुधीस्त्यक्तं भोक्तुं जहाति महत्
महत्तपः शय्यातलादपि तु कोऽपि भयं प्रपातात् तुङ्गात् ततः खलु विलोक्य किलात्मपीडां चित्रं त्रिलोकशिखरादपि दूरतुङ्गा इमान् स्वयं न तपसा पतनाद् बिभेति विशुध्यति दुराचारा सर्वोऽपि तपसा ध्रुवं करोति मलिनं तच्च किल सर्वाधरः परः सन्तेव कौतुकशतानि जगत्सु किन्तु विस्मापकं तदलमेतदिहद्वयन्ना पीत्वामृतं यदि भवन्ति वृषष्टपुण्या सम्प्राप्य संयमनिधिं यदि च त्यजन्ति इह विनिहत बह्वा रम्भवायोरुशत्रो रूपचितनिजशक्तेर्नापराकोप्यपाया अशनशयनयानस्थानदत्तावधानः कुरु तव परिरक्षा मान्तरान् हन्तु कामः अनेकान्तात्मार्थप्रसवफलभारातिविनते वचः पर्णाकीर्णे विपुलनैशाखा शतयुते समुत्तुङ्गे सम्यक् प्रततमतिमूले प्रतिदिनं श्रुतस्कन्दे धीमान् रमयतु मनोमर्कटममुं तदेव तत्तद्रूपं प्राप्नुवन् विरंस्ति इति विश्वमनाद्यन्तं चिन्तयेद् विश्ववित् सदा एकमेकक्षणे सिद्धं द्रव्योत्पत्तिव्यात्मकम् अवादितान्यत्प्रत्ययान्यथानुपत्तितः न स्थास्नु न क्षणविनाशि न बोधमात्रं नाभावमप्रतिहतप्रतिभासरोधात् तत्त्वं प्रतिक्षणभवत्तद् तत्स्वरूपमाद्यन्तहीनमखिलञ्च तथा यथैकं ज्ञानस्वभावा स्यादात्मा स्वभावावाप्तिरच्युति तस्मादच्युतिमाकाङ्क्षन् भावेज्ञानभावनां ज्ञानमेव फलं ज्ञाने ननु श्लाघ्यमनस्वरम् अहो मोहस्य माहात्म्य मन्यदप्यत्र मृग्यते शास्त्राग्नो मणिबद्भव्यो विशुद्धो भाति निर्वृता अंगारवत् खलो दीप्तो मली वा भस्म वा भवेत् मुहुः प्रसार्य संज्ञानं पश्यन् भावान् यथा स्थितान् प्रीति निराकृत्य ध्यायेदध्यात्मविन्मुनिः द्वेषणोद्वेषणे यावत् तावत् भ्रान्तिर्भवार्णवे आवृत्ति परिवृत्तिभ्यां जन्तोर्मन्थानुकारिण मुच्यमानेन पाशेन भ्रान्तिर्बन्धश्च मन्थवत् जन्तोस्तथा सुमोक्तव्यो येनाभ्रान्तिरबन्धनं रागद्वेषकृताभ्यां जन्तोर्बन्धः प्रवृत्तिवृत्तिभ्यां तत्त्वज्ञानकृताभ्यां ताभ्यामेवेक्षिते मोक्ष शानुरागबुद्धिर्गुणदोषकृता करोति खलु पापं तद्विपरीतात् पुण्यं तद्भयरहिता तयोर्मोक्षम् मोह बीजाद्रतिदेशो बीजान्मूलाङ्कुराविव तस्माज्ज्ञानाग्निना दाह्यं तदेतो निर्दिदक्षुणा पुराणो ग्रहदोषोत्थो गम्भीरा संगतिः सरुक् त्यागजात्यादिना मोहव्रणा शुद्ध्यति रोहति शुहदा सुखयन्तः स्युर्दुःखयन्तो यदिद्विषः शुहदोऽपि कथं शोच्याद्विषो दुःखयितुं मृता अपरमरणे मत्वात्मीयानलङ्घ्यतमेरुदन् क्लपतितरान् स्वस्मिन् मृत्यो तथास्य जडात्मना विभयमरणे भूयासाद्यं यशः परजन्म वा कथमिति सुधीः शोकं कुर्यान् मृतेऽपि न केनचित् हाने शोकस्ततो दुःखं लाभाद्रागस्ततः सुखं तेन हानावशोकासन् सुखी स्यात् सर्वथा सुधी सुखी सुखमें हान्यत्र दुखी दुःखं समुष्णुते सुखं सकलसन्न्यासो दुःखं तस्य विपर्ययः मृत्योर्मृत्यन्तरप्राप्तिरुत्पत्तिरिह तत्र प्रमुदितान्मन्ये पाश्चात्ये पक्षपातिनः अधीत्य सकलं श्रुतं चिरमुपास्य घोरं तपो यदीक्षसि फलं तयोर्हि लाभपूजादिकं छिनत्सि सुतपस्तरो प्रसवमेव शून्याशयः कथं समुपलप्स्यसे सुरसमस्य पक्वं फलं तथा श्रुतमधीश्वशश्वदिः लोकपङ्क्तिविना शरीरमपि शोषय प्रथितकाय संक्लेशनै कषाय विषयद्वेषो विजयसे यथा दुर्जयान् शमं हि फलमामनन्ति मुनयस्तपः शास्त्रयो दृष्ट्वा जनं व्रजसि किं विषयाभिलाषं स्वल्पोऽप्यसो तव महज्जनयत्यनर्थं स्नेहादुपक्रमजुषो हि यथा तुरस्य दोषो निषिद्धचरणं न तथेतरस्य अहितविहित प्रीतिः प्रीतं कलत्
क्षत्रमपि स्वयं सकृदकृतं श्रुत्वा सद्यो जहाति जनोप्ययम् स्वहितनिर्ता साक्षाद्दोषं समीक्ष्य भवे भवे विषय विश्वद्ग्रासाभ्यासं कथं कुरुते बुध आत्मन्यात्मविलोपनात्मचरितैराशीर्दुरात्मा चिरन् स्वात्मा सकलात्मनीन चरितैरात्मीकृतैरात्मना आत्मेत्यां परमात्मतां प्रतिपतन् प्रत्यात्मविद्यात्मक स्वात्मोत्थात्मसुखो निषीदसि लसन् नध्यात्ममध्यात्मना अनेन सुचिरं पुरा त्वमिहि दासवद्वाहितस्ततो न शनसामि भक्तरसवर्जनादिक्रमै क्रमेण विलयावद् विशेषैरिदन् कदर्थय शरीरकं रिपुमिवाद्यहस्तागतम् आदौ तनोर्जननमत्र हतेन्द्रियाणि काङ्क्षन्ति तानि विषयान् क्षिमाश्चमान हानिप्रयास भय पाप कुयोनि दास्युर्मूलं ततस्तनुरनर्थ परम्पराणां शरीरमपि पुष्णन्ति सेवन्ते विषयानपि नास्तहो दुष्करं नृणां विषाद्वाञ्छन्ति जीवितुं तस्ततश्चत्रस्यन्तो विभावर्यां यथा मृगा वनाद्विशन्त्युपग्रामं कलौ कष्टं तपस्विनः परं गार्हस्थ्यमेवाद्य तपसो भावी जन्मन स्वः स्त्रीकटाक्षलुण्टाकैर्लुप्तवैराग्यसम्पदा स्वार्थं भ्रंशन् त्वमभिगणयन् त्यक्तलज्जाभिमान सम्प्राप्तोऽस्मिन् परिभवसतैर्दुःखमेतत्कलत्रं नान्वेत्ति त्वां पदमपि पदा विप्रलुब्धोऽसि भूय सख्यं साधो यदि मतिमान् माग्रहीर्विग्रहेण न कोऽप्यन्योन्येन व्रजति समवायं गुणवता गुणिकेनापि त्वं समुपगतवान् रूपिभिरसौ न ते रूपं ते यानुपव्रजसि तेषां गतमतिस्ततश्छिद्यो भेद्यो भवसि भवदुःखो भववने माता जातिः पिता मृत्युरादिव्याधि सहोद्गतो प्रान्ते जन्तुर्जरा मित्रं तथाप्यासा शरीरके शुद्धोपशेष विषयावगमोऽप्यमूर्तो आत्मन् त्वमप्यतितराम् अशुचीकृतोऽसि मूर्तं सदा शुचिविचेतन मन्यदत्र किं वा न दूषयति धिग्दिग्धं शरीरं हाहतोऽसि तराञ्जन्तो येनास्मिस्तव साम्प्रतं ज्ञानं कायाशुचिज्ञानं तत्यागः किल साहसम् अपि रोगादिभिवृद्धिर्नायति खेदं रक्षति उडुपस्थस्य कः क्षोभा प्रवृद्धेऽपि नदी जले यातामयं प्रतिविधाय तनौ वसेद्वा नोचेत्तनु त्यजतु वा दुतयी गतिः स्यात् लग्नाग्निमावसति वह्निमपो यज्ञैहि निर्याय वा व्रजति तत्र सुधी किमास्ते शिरस्थं भारमुत्तार्य स्कन्धे कृत्वा सुयत्नता शरीरस्थेन भारेण अज्ञानी मन्यते सुखं यावदस्ति प्रतीकारस्तावत् कुर्यात् प्रतिक्रियां तथाप्यनुपशान्तानामनुद्वेगः प्रतिक्रिया यदादाय भवेज्जन्मी त्यक्त्वा मुक्तो भविष्यति शरीरमेव तत्त्याज्यं किं शेषै क्षुद्रकल्पनै नयेत सर्वासु चिप्रायं शरीरमपि पूज्यताम् सोऽप्यात्मा येन न स्पृश्यो दुश्चरित्रं दिगस्तु तत् सादिराद्यो भागा स्यात् ज्ञानवृत्त्यादिरन्वितः ज्ञानादयस्तृतीयस्तु संसारेव त्रयात्मकः भागत्रयमिदं नित्यमात्मानं बन्धवर्तिनं भागद्वयात् पृथक् कर्तुं यो जानाति स तत्त्ववित् करोतु न चिरं घोरं तपः क्लेशासहो भवान् चित्तसाध्यान् कषायारीन् न जयेत् तदज्यता सरसीयावन्निर्मलेऽप्यत्यगाधे वसति खलु कषायाग्राहचक्रं समन्तात् श्रुतिगुणगणोऽयं तत्र तावद्विशङ्कं सैमशं विशेषैस्तान् विजेतुं यतस्व त्वा हेतुफले किलात्र सुधियस्तां सिद्धिमामुत्र किं वाञ्छन्ता स्वयमेव साधनतया शंसन्ति सन्तं मनः तेषामाखुबिडालकेति तदिदं धिक्धिक्कले प्राभवम् येनेतेऽपि फलद्वयप्रलयना दूरं विपर्यासिताः उद्युक्तस्त्वं तपस्यधिकमभिभवं त्वामगच्छन् कषाया प्राभुद्बोधोऽप्यगाधो जलमिव जलधौ किन्तु दुर्लक्षमन्यै निर्व्यूढे
प्रवाहे सलिलमिव मना निम्नदेशेष्वश्यं मात्सर्यन्ते सतुल्यैर्भवति परवशात् दुर्जयं तज्जहि चित्तस्थमप्यनवबुद्धिहरेण जाड्यात् क्रुद्ध्वा बहिः किमपि दग्धमनङ्गबुद्ध्या घोरामवाप सहितेन कृतामवस्थां क्रोधोदयाद्भवति कस्य न कार्यहानिः चक्रं विहाय निज दक्षिण बाहु संस्थं यत्प्राव्रजन्ननु तदेव सतेन मुक्तः क्लेशं तमाप किल बाहुबली चिराय मानो मनागपि हतिं महतिं करोति सत्यं वाचि मतो श्रुतं हृदि दया शौर्यं भुजे विक्रमो लक्ष्मीर्दानमनूनमर्थि निचये मार्गे गति निर्वृते येषां प्रागजनीहतेऽपि निरहङ्काराश्रुतेर्गोचरास् चित्रं सम्प्रतिलेशितोऽपि न गुणास्तेषां तथाप्युद्यता वसति भुवि समस्तं सापि सन्धारितान्यैरुदरमुपनिविष्टा सा च ते वा परस्य तदपि किल परेशान् ज्ञानकोणे निलीनं हति कथमिहान्यो गर्वमात्माधिकेषु यशो मारीचीयं कनकमृगमाया मलिनितं हतोऽश्वत्थामोक्त्या प्रणयलघुरासीद्यं सुतः सकृष्णा कृष्णोऽभूत् कपटबहुवेषेण नितरामपि छद्माल्पं तद् विषमिव हि दुग्धस्य महतः इयं माया महागर्तान् मिथ्याघनतमोमयात् यस्मिन् लीना न लक्ष्यन्ते क्रोधादि विषमाहेय प्रच्छन्न कर्म मम कोऽपि न वेत्ति धीमान् ध्वंसं गुणस्य महतोऽपि हि मेति मंस्था कामङ्गिलन्धवलदीदिति धौतदाहं गूढोऽप्यबोधि न विधुंस विधुन्तु दहकै वनचर्वयाद धावन् देवाल्लताकुलवालधि किल जलतया लोलो बालब्रजे विचलं स्थित वत्सा चमरस्तेन प्राणेरपि प्रवियोजितः परिणत्र श्यामप्रायेणेवं विदाहि विपत्तयः विषयवृत्ति संगत्यागः कषाय विनिग्रह शम्यं दमास्तत्त्वाभ्यासास्तपश्चरणोद्यमः निमित्तमनो वृत्तिर्भक्तिर्जिनेषु दयालुता भवति कृतनः संसाराब्धेस्तटे निकटे सति यम नियम नितान्तः शान्तबाह्यान्तरात्मा परिणमित समाधि सर्वसत्वानुकंपी विहित हितमिताशी क्लेशजालं समूलं दहति निहित निद्रो निश्चिताध्यात्मसारः समधिगत समस्ता सर्वसावद्य दूरा सुहित निहित चित्ता शांत सर्व प्रचारा स्वपर सफल जल्पा सर्वसंकल्प मुक्ता कथमिहि न विमुक्तेर्भाजनन्ते विमुक्ता दासत्वं विषय प्रभोर्गतवता मात्मापि येषां परस् तेषां भो गुणदोष शून्य मनसां किं तत्पुनर्नश्यति भेतव्यं भवतेव यस्य भुवन प्रद्योतिरत्नत्रयं काम्यन्तीन्द्रियतस्कराश्च परितस्त्वां तन्मुहुर्जाग्रहि रम्येषु वस्तुवनितादिषु बीतमोहो मुह्योद्वृथा किमिति संयम साधनेषु धीमान् किमामय भयात् परिहृत्य भुक्तिं चित्तौषधिं व्रजति जातु चिदप्यजीर्णं तपः श्रुतमिति द्वयं बहिरुदीर्यरूढं यदा कृषिफलमिवालये समुपलीयते स्वात्मनि कृषिवल एवोज्झिता कर्णचोरबादादिभिः तदा हि मनुते यति स्वकृतकृत्यतां धीरधि अष्टार्थस्य न मे किमप्यमिति ज्ञानाबले पादमु नोपेक्षस्व जगत्त्रयेकडमरं निःशेषया साद्विषं पश्याम्भो निधिमप्यगाधसलिलं बाबाद्यते वाडवः क्रोडीभूत विपक्षिकस्य जगते प्राणेन शान्तिः कुतः स्नेहानुबद्धहृदयो ज्ञानचरित्रान्वितोऽपि नाश्लाघ्य दीप इवापादयिता कज्जलमलिनस्य कार्यस्य तेरति मायातः पुनरतिमुपागता तृतीयं पदमप्राप्य बालिशो बदसीदसि तावद्दुःखाग्नितप्तात्मा यः पिण्डा सुखसीकरै निर्वासी निर्वृताम्भोधौ यावत्त्वन्न निमज्जसि मुमुक्षुं मोक्षसु सम्यक्त्वसत्यङ्कार स्वसात्कृतं ज्ञानचारित साकल्य मूलेन स्वकरे कुरु शेषमद्वैतमभोग्य भोग्यं निर्वृति वृत्त्यो परमार्थकोट्याम् अभोग भोग्यात्म विकल्प बुद्ध्या
निवृत्तिमभ्यस्यतु मोक्षकांक्षी। निवृत्तिं भावेद्यावन्निवृत्त्यं तदभावता नावृत्तिर्न निवृत्तिश्च तदेव पदमव्ययम्। गद्वेषौ प्रवृत्ति स्यान्निवृत्तिस्तन्निषेधनम् तौ च बाह्यार्थसम्बद्धौ तस्मात्तांस् परित्यजेत्। भावयामि भवावर्ते भावना प्रागभाविता भावे भावितानेति भवाभावाय भावना। शुभाशुभे पुण्यपापे सुख दुःखे च षट्त्रयम् हितमाद्यमनुष्ठेयं शेषत्रयमथाहितम्। तत्रापि आद्यं परित्याज्यं शेषो नास्ता स्वतः स्वयं। शुभञ्च शुद्धे त्यक्त्वान्ते प्राप्नोति परमं पदम्। अस्त्यात्मास्तमितादिबन्धनगतस्तद्बन्धनान्याश्रवै ते क्रोधादिकृता प्रमादजनिता क्रोधादयस्ते वृतात् मिथ्यात्वोपचितात् स एव समला कालादिलब्धौ क्वचित् सम्यक् त्वव्रत दक्षता कलुषता योगैः क्रमान्मुच्यते। ममेदमहमस्येति प्रीतिरीतिर्बोधिता क्षेत्रे क्षेत्रीयते यावत् तावत् काशा तपः फले। मामन्यमन्यं मां मत्वा भ्रान्तो भ्रान्तो भवार्णवे नान्योऽहमहमेवाह मन्योऽन्योऽहमस्ति न। तो जन्मनियेनेन निबिडन् निष्पादितो वस्तुना बाह्यार्थे करते पुरा परिणतः प्रज्ञात्मना साम्प्रतं तन्निधनाय साधनमभूद्वैराग्यकाष्ठास्पृशो दुर्बोधम हि तदन्यदेव विदुषा मत्प्राकृतं कौशलम्। अधिकः क्वचिदाश्लेष क्वचिद् हीना क्वचित् समा क्वचिद् विश्लेष एवायं बन्धमोक्षक्रमो मतः। तस्य पुण्यं च पापं च निष्फलं गलते स्वयं स योगी तस्य निर्वाणं न तस्य पुनराश्रवः। महातपस्तडागस्य संवृतस्य गुणाम्भसा मर्यादापाली बन्देल्पा मप्युपेक्षिष्टमाक्षतिम्। दृढ़कुप्तिकपाट संवृतिर्धृतिभित्तिर्मति पाद संभृति यतिरल्पमपि प्रपद्यन् रन्धम कुटलेर्विकृते ग्रहाकृति। स्वान् दोषान् हन्तुमुद्यक्तस्तपोभिरति दुर्धरै तानेव पोषयत्यज्यः परदोषकथासनै। दोषा सर्वगुणाकरस्य महतो देवानुरोधात् क्वचित् जातो यद्यपि चन्द्रलाञ्छनसमस्तं द्रष्टुमन्दोऽप्यलं द्रष्टाप्नोति न तावदस्य पदवीमिन्दोकलङ्कं जगत्। विश्वं पश्यति तत्प्रभा प्रकटितं किं कोऽप्यगा तत्पदम्। यद्यद्याचरितं पूर्वं तत्तज्ज्ञानचेष्टितम् उत्तरोत्तर विज्ञानाद् योगिनः प्रतिभासते। अपि सुतपसा मासा बल्लिर्शिखा तरुणायते भवति हि मनोमूले यावन्ममत्वजलार्दता। इति कृतधियः कृच्छारम्भैश्चरन्ति निरन्तरं चिरपरिचितदेहेऽप्यस्मिन्नतीव गतस्पृहा। क्षीरनीरवद्भेदरूपतस्तिष्ठतोरपि च देहदेहिनो भेद एव यदि भेदवत्स्वलम् अय वस्तुषु बदात्र का कथा। तप्तोऽहं देहसंयोगात् जलं वा नलसंगमात् इति देहं परित्यज्य शीतीभूताः शिवेशिनः। अनादिचय समृद्धो महामोहो हृदय स्थितः सम्यक् योगेन एर्वान्तस्तेषामूर्ध्वं विशुध्यति। एकेश्वरमिहेकतामभिमता वाप्तिं शरीरच्युतिं दुःखं दुष्कृतनिष्कृतिं सुखमलं संसारसौख्योज्जनं सर्वत्यागमहोत्सवव्यतिकरं प्राणं व्ययं पश्यतां किं तद्यन्यसुखाय तेन सुखिना सत्यं सदा साधव। आकृष्योग्रतपोबलैरुदयगो पुच्छं यदा नीयते तत्कर्मन् स्वयमागतं यदि विदा को नाम खेदस्तदा। यात्यभ्यो विजिगीषुणा यदि भवेदारम्भकोरि स्वयं वृद्धि प्रत्युत नेतुरप्रतिहता तद्विग्रहे कः क्षयः। एकाकितप्रतिज्ञा सकलमपि समुत्सृज्य सर्वं सहत्वात् भ्रान्त्या चिन्त्या सहायं तनुमिव सहसा लोच्य किञ्चित् सलज्जा सज्जीभूता स्वकार्यै। तदपगम विधिं बन्धपल्यङ्कबन्धा ध्यायन्ति ध्वस्तमोहा गिरिगहन गुहा गुह्यगेहेन सिंहा। येषां भूषणमङ्गसङ्गतरजस्थानं शिलायास्थलं शय्या सरकरलामहि सुविहिता गेहं गुहाद्वीपिनाम्। आत्मात्मीय विकल्प भीत मतयस
त्रुट्यत्तमो ग्रन्थया तेनो ज्ञानधना मनांसि पुनतां मुक्तिस्पृहा निःस्पृहा दूरारूढ़ तपोनुभाव जनित ज्योति समुत्सर्पणे रन्तस्तत्त्वमदा कथम कथमपि प्राप्यं प्रसादं गता विश्रब्दं हरिणी बिलोल नयनैरापीयमाना वने धन्यास्ते गमयन्त चिन्त्य चरितैर्धीराश्चिरं वासरान् येषां बुद्धिर्लक्ष्यमाण हृदयो आसात्मनोरन्तरं गत्वोच्चैरभिधाय भेदमणियोरारान्न विश्राम्यति निरन्तर्विनिवेशिता शमधनैर्बाडम्बैर्व्याप्तया तेषां नोत्र पवित्रयन्तु परमापादोत्थिता पांसवः यत्प्राग्जन्मनि सञ्चितं तनुभृता कर्माशुभं वाशुभं तद्देवं तदुदीर्णादनुभवन् दुःखं सुखं वागतं कुर्याद्यः शुभमेव सोऽप्यभिमतो यस्तु योच्छित्तये सर्वारम्भ परिग्रह ग्रह परित्यागी सबन्धः सतां सुखं दुःखं वा स्यादिह विहित कर्मोदयवशात् कुतः प्रीतिस्तापा कुतीति विकल्पाद्यदि भवेत् उदासीनस्तस्य प्रगलति पुराणं नहि नवं समास्कन्दत्येष स्फुरति सुविदग्धो मणिरिव सकल विमल बोधो देह गेहे विनिर्यन् ज्वलनेव सकाष्ठन् निष्ठुरं भस्मयित्वा पुनरपि तद्भावे प्रज्वलत्वज्जलः सन् भवति यतिवृत्तं सर्वताश्चर्यभूमि गुणी गुणमयस्तस्य नाशस्तन्नाशयिष्यते अतेव हि निर्वाणं शून्यमन्यैर्विकल्पितं जातो नश्वरो मूर्ता कर्ता भोक्ता सुखी बुधा देहमात्रो मलिर्मुक्तो गत्वोर्ध्वमचलः प्रभु स्वाधीन्या दुःखमप्यासीत् सुखं यदि तपस्विनां स्वाधीन सुख संपन्ना नासिद्धा सुखिनः कथम् इति कतिपय वाचां गोचरीकृत्य कृत्यं रचितमुचितमुच्चैश्चेतसाञ्चित्त रम्यम् इदमविकलमन्तः सन्ततं चिन्तयन्तः सपदि विपदपेतामाश्रयन्तो श्रियन्ते जिनसेनाचार्यपादस्मरणाधीन चेतसां गुणभद्रवदन्तानां कृतिरात्मानुशासनम्।